नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः श्रीगुरुभ्यो नमः। नमस्ते। सुन्दरकाण्डं चैप्टर 54। अथ श्रीमद्वाल्मीकिरामायणे सुन्दरकाण्डे 54 सर्गः। लङ्कादहनम्। वीक्षमाणस्ततो लङ्कां कपिकृतमनोरथः वर्धमानसमुत्साहः कार्यशेषम् अचिन्तयत्। किन्नु कल्व वसिष्ठं मे कर्तव्यम् इह साम्प्रतम् यदेषां रक्षसां भूयः सन्तापजननं भवेत्। वनं तावत् प्रमथितं प्रकृष्टा राक्षसा हताः बलैकदेशक्षपितः शेषं दुर्गविनाशनम्। दुर्गे विनाशिते कर्म भवेत् सुखपरिश्रमम्। अल्पयत्नेन कार्येऽस्मिन् मम स्यात् सफलश्रमः। यो ह्ययं मम लाङ्गूले दीप्यते हव्यवाहनः अस्य सन्तर्पणं न्याय्यं कर्तुमेभिर्गृहात्तमैः। ततः प्रदीप्तलाङ्गूलः स विद्युतिवतो यदः भवनाग्रेषु लङ्काया विचचार महाकपिः। गृहात् गृहं राक्षसानाम् उद्यानानि च वानरः वीक्षमाणो ह्यसन्त्रस्तः प्रासादांश्च चचारसः। अवप्लुत्य महावेगः प्रहस्तस्य निवेशनम् अग्निं तत्र स निक्षिप्य श्वसनेन समाबली। ततोऽन्यत्पुप्लुवे वेश्म महापार्श्वस्य वीर्यवान् मुमोच हनुमानग्निं कालानलशिखोपमम्। वज्रदंष्ट्रस्य च तथा पुप्लुवे च महाकपिः शुकस्य च महातेजा सारणस्य च धीमतः। तथाच्छेन्द्रजितो वेश्म ददाह हरियूथपः जम्बुमाले सुमालेश्च ददाह भवनं ततः। रश्मिकेतोश्च भवनं सूर्यशत्रोस्तथैव च ह्रस्वकर्णस्य दंष्ट्रस्य रोमशस्य च रक्षसः। युद्धोन्मत्तस्य मत्तस्य ध्वजग्रीवस्य रक्षसः विद्युज्जिह्वस्य घोरस्य तथा हस्तिमुखस्य च कराळस्य विशालस्य शोणिताक्षस्य चैव हि कुम्भकर्णस्य भवनं मकराक्षस्य चैव हि यज्ञशत्रोश्च भवनं ब्रह्मशत्रोस्तथैव च नरान्तकस्य कुम्भस्य निकुम्भस्य दुरात्मनः वर्जयित्वा महातेजा विभीषणगृहं प्रति क्रममाणक्रमेणैव ददाह हरिपुङ्गवः। तेषु तेषु महार्हेषु भवनेषु महायशाः गृहेष्वृद्धिम् अतामृद्धिं ददाह स महाकपिः। सर्वेषां समतिक्रम्य राक्षसेन्द्रस्य वीर्यवान् आससादाथ लक्ष्मीवान् रावणस्य निवेशनम्। ततस्तस्मिन् गृहे मुख्ये नानारत्नविभूषिते मेरुमन्दरसङ्काशे सर्वमङ्गलशोभिते प्रदीप्तमग्निमुत्सृज्य लाङ्गूलाग्रे प्रतिष्ठितम्। ननाद हनुमान् वीरो युगान्ते जलदो यथा श्वसनेन च संयोगात् अतिवेगो महाबलः कालाग्निरिव जज्वाल प्रावर्धत हुताशनः। प्रदीप्तमग्निं पवनः तेषु वेश्मस्य चारयत् अभूच्छ्वसन संयोगात् अतिवेगो हुताशनः। तानि काञ्चन जालानि मुक्ता मणिमयानि च
भवनानि व्यशीर्यन्त रत्नवन्ति महान्ति च तानि भग्नमिमानानि निपेतुर्धरणीतले भवनानीव सिद्धानाम् अम्भरात् पुण्यसंक्षये सञ्जज्ञेतुमलः शब्दो राक्षसानां प्रधावताम् स्वे स्वे गृहपरित्राणे भग्नोत्साहोर्जितश्रियाम् नूनमेषोऽग्निरायातः कपिरूपेण इति क्रन्दन्त्यः सहसा पेतुः स्तनन्धयधरः स्त्रियः काश्चित् अग्निपरीताङ्ग्यो हर्म्येभ्यो मुक्तमूर्धजाः पतन्त्यो रेजिरेब्रेभ्यः सौदामिन्य इवाम्बरात् व्रजविद्रुम वैडूर्यम् उक्ता रजतसंहितान् विचित्रान् भवनान् धातून् स्यन्दमानान् ददर्श सः नाग्निस्तृप्यति काष्ठानां तृणानां च यथा तथा हनूमान् राक्षसेन्द्राणां वधे किञ्चिन्न तृप्यति न हनूमत् विशस्तानां राक्षसानां वसुन्धरा क्वचित् किंशुक संकाशा क्वचित् चाल्मलिसन्निभाः क्वचित् कुङ्कुम संकाशाः शिखा वह्नेश्च काशिरे हनूमता वेगवता वानरेण महात्मना लङ्कापुरं प्रदग्धन्त रुद्रेण त्रिपुरं यथा ततस्तु लङ्कापुरपर्वताग्रे समुत्थितो भीमपराक्रमोऽग्निः प्रसार्य चूडा वलयं प्रदीप्तो हनूमता वेगवता विसृष्टः युगान्तकालानलतुल्यवेगः समारुतोऽग्निर्ववृधे दिवि स्पृक् विधूमरश्मिर्भवनेषु सक्तो रक्षशरीराज्यसमर्पितार्चिः आदित्यकोटिसदृशां सुतेज लङ्कां समस्तां परिवार्य तिष्ठन् शब्दैरनेकैरशनिप्ररूढैः बिन्दन्निवाण्डं प्रभभौ महाग्निः तत्राम्बरादग्निरतिप्रवृद्धो रुक्षप्रभः किंशुक पुष्पचूडः निर्वाणधूमाकुलराजयश्च नीलोत्पलाभा प्रचकाशिरेभ्राः वज्री महेन्द्रस्त्रिदशेश्वरो वा साक्षाद्यमो वा वरुणो निलो वा रुद्रोऽग्निरर्को धनदश्च सोमो न वानरोऽयं स्वयमेव कालः किं ब्रह्मणः सर्वपितामहस्य सर्वस्य धातोश्चतुराननस्य इहागतो वानररूपधारी रक्षोपसंहारकरः प्रकोपः किं वैष्णवं वा कपिरूपमेत्य रक्षो विनाशाय परं सुतेजः अनन्तमव्यक्तमचिन्त्यमेकं स्वमायया साम्प्रतमागतं वा इत्येवमूचोर्बहवो विशिष्टा रक्षो गणास्तत्र समेत्य सर्वे सप्राणिसङ्घां समृहां सवृक्षां दग्धां पुरीं तां सहसा समीक्ष्य ततस्तु लङ्का सहसा प्रदग्धा स राक्षसा साश्वरथा स नागा सपक्षिसङ्घा समृगा सवृक्षा रुरोददीनातुमलं सशब्दम् हातातः पुत्रककान्तमित्र हा जीवितं भोगयुतं सुपुण्यं रक्षोभिरेवं बहुधा ब्रुवद्भिः
शब्दः कृतो घोरतरः सुभीमः हुताशनज्वालसमावृता सा हतप्रवीरा परिवृत्तयोधा हनूमतः क्रोधबलाभिभूता बभूव शापोपहतेव लङ्का ससम्भ्रमत्रस्य विषण्णराक्षसाम् समुज्ज्वलज्वालहुताशनाङ्किताम् ददर्श लङ्काम् हनुमान् महामनाः स्वयम्भुकोपापहतामिवावनिम् भङ्क्त्वा वनम् पादपरत्नसङ्कुलम् हत्वा तु रक्षांसि महान्ति संयुगे दग्ध्वा पुरीं ताम् गृहरत्नमालिनीम् तस्थौ हनूमान् पवनात्मजः कपिः त्रिकूटशृङ्गाग्रतले विचित्रे प्रतिष्ठितो वानरराजसिंहः प्रदीप्तलाङ्गूलकृतार्चिमाली व्यराजतादित्य इवांशुमाली स राक्षसांस्तान् सुबहूंश्च हत्वा वनञ्च भङ्क्त्वा बहुपादपं तत् विसृज्य रक्षो भवनेषु चाग्निम् जगाम रामम् मनसा महात्मा ततस्तु तं वानरवीरमुख्यम् महाबलं मारुततुल्यवेगम् महामतिं वायुसुतं वरिष्ठम् प्रतुष्टुवर्देव गणाश्च सर्वे भङ्क्त्वा वनं महातेजा हत्वा रक्षांसि संयुगे दग्ध्वा लङ्कापुरीं रम्यां रराजस महाकपिः लङ्कां समस्तां सन्दीप्य लाङ्गूलाग्निं महाबलः निर्वापयामास सदा समुद्रहरिसत्तमः तं दृष्ट्वा वानरश्रेष्ठं हनुमन्तं महाकपिम् कालाग्निरिति सञ्चिन्त्य सर्वभूतानि तत्र सुः देवांश्च सर्वे मुनिपुङ्गवांश्च गन्धर्वविद्याधरपन्नगाश्च भूतानि सर्वाणि महान्ति तत्र जग्मुः परां प्रीतिमतुल्यरूपाम् इत्यार्षे श्रीमद् रामायणे सुन्दरकाण्डे 54 सर्गाः। ॐ